अपवित्रः पवित्रो वा सर्वावस्थाङ्गतोऽपि वा यस्मरेत् पुण्डरीकाक्षं सबाह्याभ्यन्तरश्रुतिः हरिस्मृतिः सर्वविपत्तितारिणी गुरुस्मृतिः सर्वसमृद्धिकारिणी अस्माकं सर्वेषां भगवद्भक्तानां करुणादिवैराणकृता सर्वज्वरपरिहारद्वारा मरणादिभयनिवृत्त्यर्थं क्षेमस्थैर्यविजया भय आयुरारोग्यैश्वर्याभिवृद्ध्यर्थं श्रीपेजावरमठाधीशानां श्रीविश्वेशतीर्थश्रीपादानां प्रेरणया कर्तुम् अकर्तुं यथा कर्तुं समर्थस्य श्रीभारतीरमणमुख्यप्राणान्तर्गता श्रीमहाविष्णुनुग्रहसिद्ध्यर्थं यथाशक्ति यथामति भगवद्भक्तैः साकं श्रीविश्वेशतीर्थश्रीपादैः स्वप्नसूचिता श्रीविष्णुसहस्रनामस्तोत्रपारायणं नामत्रयमन्त्रजपं च वयं सर्वे कुर्मः अनुज्ञां देहि ॐ अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य भगवान् वेदव्यासऋषिः अनुष्टुप्छन्दः श्रीविश्वरूपी श्रीमहाविष्णुर्देवता श्रीमहाविष्णुः प्रसादसिद्धिरते पारायणे विनियोगः ॐ नमो भगवते वासुदेवाय ॐ विश्वाय नमः ॐ विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः शर्वशिवस्थाणरभूतादिर्मिथिरव्ययः सम्भवो भावनो भरता प्रभवप्रभुरीश्वरः स्वयंभू शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो हृषीकेशः पद्मनाभो मरप्रभुः विश्वकर्मा मनुस्पष्टास्तविष्टस्थविरो ध्रुवः अग्राह्यः शाश्वतः कृष्णो लोहिताक्षः प्रतरतनः प्रभूतस्त्रिकगुप्धामा पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान् सुरेशः शरणं शर्मा विश्वरेताः प्रजाभवः अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिरच्युतः वृषाकपिरमेयात्मा सर्वयोग वसुर्वसुमनः सत्यः समात्मा संहितस्तमः अमोघः पुण्डरीकाक्षोषकर्मा वृषाकृतिः रुद्रो बहुशिरा भद्रविश्रुतिश्रवाः अमृतः शाश्वतस्थाणर्वरारोहो महातपाः सर्वगः सर्वविद्वानर्विश्वक्सेनो धनार्दनः वेदो वेदविदो वेदाङ्गो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृतः चतुरात्मा चतुर्व्यूहश्चतुर्द्रंष्टश्चतुर्भुजः भ्राजिष्णुरभोजनं भोक्ता सहिष्णुरजगदादिजः अनघो विजयो देता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुरमोघश्रुतिरोर्जितः अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः वेन्द्रियो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमानमेयात्मा महाधृधुक् महेश्वासो महीभर्ता श्रीनिवासः सताङ्गतिः अनिरुद्धः सदानन्दो गोविन्दो गोविदापतिः मरीचिरतमनो हंसः स्वपर्णो भुजगोत्तमः हिरण्यनाभः स्वतपः पद्मनाभः प्रजापतिः मृत्युः सर्वधृक्सिंहः सन्धाता सन्धिमा स्थिरः अजो दुर्मर्षणः शास्ता विषुतात्मा सुरारिः
गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः वाचस्पतिरुदारति अग्रणी ग्रामणे श्रीमान् अयो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो चित्तात्मा संवृतः सम्प्रमरतनः अहः संवरतको बह्निरणिरोधरणीधरः सुप्रसादः प्रसन्नात्मा विश्वधृग्विश्वभुग् विभुः सत्करता सत्कृतः साधुरजन्नरनारायणो नरः असङ्ख्येयो प्रमेयात्मा विशिष्टशिष्टकृच्छ्रुतिः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः वृषाही वृषभो विष्णुर्वृषपर्वा वृषोदरः वरधनो वर्धमानश्च विविक्तश्रुतिसागरः सुभुजो दुर्धरो वान्द्रो वसुतो वसुः नैकरूपो बृहद्रूपः श्रीविष्टप्रकाशनः स्वस्ते ज्योतिथिधरप्रकाशात्मा प्रकाशनः तत्स्पष्टाक्षरो मन्तश्चन्द्राभास्करस्थितिः अमृताक्षोद्भवो भानुशबिन्दुः औषधं जगतस्य सत्यधर्मपराक्रमः भूतभूयभवन्नाथः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः युगादिकृद्युगावर्तो नैकमायो महाशनः दृशो व्यक्तरूपश्च सहस्रचितनन्दजित् इष्टो विशिष्टशिष्टेष्टशिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्करता विश्वबाहुर्महीधरः अच्युतः प्रतितः प्राणः प्राणदो वासवानुजः अपां निधिरधिष्ठानमप्रमत्तः प्रतिष्ठितः स्कन्दः स्कन्दधरो धृयो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तारः शूरः शौर्जनेश्वरः अनुकूलः शतावर्तः पद्मी पद्मनिभेक्षणः पद्मनाभोरविन्दाक्ष पद्मगर्भः शरीरभृत् महृदिरुद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलः शरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवासमिरिञ्जयः ऋक्षरो रोहितो मार्गो हेतुरुदामोदरः सहः महीधरो महाभागो वेगवानमितर्षणः उद्भवक्षोभणो देवः श्रीगर्भः परमेश्वरः करणं कारणं करता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परर्दिः परमस्पष्टस्तुष्टस्पष्टसुभीक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्याणप्रमाणं बीजमूययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णस्तविष्टो भूधर्मयूपो महामकः नेमिर्नक्षत्रीक्षमक्षामसमीहनः यज्ञैत्यो महेन्द्रस्तः सत्रं सताङ्गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुहृतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत् मनोहरोजितक्रोधो वीरबाहुरविदारणः स्वापनस्ववशो व्यापी नैकात्मानेककर्मकृत् वत्सरो वत्सीरत्नगरभूधनेश्वरः धर्मकृद्धर्मी सदसक्षरमक्षरम् अभिज्ञाता सहस्रांशुरविधाता कृतलक्षणः हस्तिनेमिः सत्त्वस्तः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोप्ता ज्ञानगम्यः पुरातनः शरीरे वृद्धोक्ता कपीन्द्रो भूरिदक्षिणः सोमपो मृतपः सोमः पुरुषः पुरुषोत्तमः विनयो जयः सत्यसन्धो दाशारः सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्बुदनतात्मा महोदतिशयोऽन्तकः जो महारस्वाभाव्योजिता मित्रप्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः हर्षः कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गः कृतान्तकृत् महावराहो गोविन्दः शुषेणः कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः देधास्वाङ्गोचितः कृष्णो दृढः सङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः
भगवान् भगः नन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः सुधन्वाः खण्डपरशुरदारुणो द्रविणप्रदः दिवस्पृक्सरवदृग्व्यासो वाचस्पतिरयो निजः त्रिसामासमघर्षामनिर्वाणं भेषजम्भिषक् सन्न्यासकृत्तमश्रान्तो निष्ठा शान्तिः परायणम् शुभाङ्गः शान्तिदस्रष्टा कुमुदः कुवलेशयः गोहितो गोपतरगोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेमकृत्तिवः श्रीवत्सवत्स श्रीवास श्रीपतिश्रीपताम्बरः श्रीधश्रीश श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीकर श्रेय श्रीमान् लोकत्रयाश्रयः स्वक्षस्वङ्गशतानन्दो नन्दर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिस्तिन्न संशयः वीरणः सर्वतश्चक्षुरमीशः शाश्वतस्थिरः भूषयो भूषणो भूतर्विशोकशोकनाशनः अर्तिष्मानर्तितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रत्यतः प्रद्युम्नोऽमितविक्रमः कालनेमिनिः वीरः शौरिः शूरिधनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिः हरिः कामदेवः कामपालः कामीकान्तकृतागमः अनिरदेशवपुरविष्णुधीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्मविवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाकृतुर्महायज्वा महायज्ञो महाहविः स्तव्यस्तव प्रियस्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः शूरसेनो यतुश्रेष्ठः सन्निवासः सुयामनः भूतावासो वासुदेवः सर्वासुनिलयो नलः दर्पः दर्पतो तृप्तो द्रुधरोधा पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिर्व्यक्तः शतमूर्तिः शताननः एकोनैकः सवः कः किं यत्तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी वीरः विषमः शून्यो घृतशीरचलस्थलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकधृक् सुमेधमेधजो धन्यः सत्यमेधधराधरः तेजो ऋषोतिथिधरः सर्वशस्त्रभृताम्बरः प्रग्रहो निग्रहो व्यग्रो नेकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपात् समावर्तो निवृत्तोदयोतरतिक्रमः दुर्लभोतरगमो दुर्गोतरावासोतरारिः शुभाङ्गो लोकसारङ्गः सुतन्तस्तन्तवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्को वादसनः शृङ्गीतयन्तः सर्वविद्यये सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महाहृदो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः परजन्यः पावनोऽनिलः अमृतांशोऽमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुरतः सिद्धः शत्रुदिशत्रुतापनः निग्रोधोदुम्बरोऽश्वष्टस्ताणोरान्द्रनिषूदनः सहस्राक्षः सप्तजिह्वः सप्तैधः सप्तवाहनः अमूर्तिरनघोदिन्त्यो भयकृद्भयनाशनः आर्धहत्कृशस्तूरोरबृंहिर्गणो अधृतः स्वधृतः स्वास्यः प्राग्वंशो वंशवर्धनः वरभृत्कथितो योगी योगीशः सर्वकामदः श्रमश्रमणः वा युवाहनः धनुर्धरो धनुर्वेदो दण्डोदमयितादमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायः प्रियारोहः प्रियकृत्प्रीतिवर्धनः वायसगतिर्ज्योतिः सुरुचिरहुतभुग्विभुः रविर्विरोचनः सूर्यः सवितारविरोचनः अनन्तो हुतभुग्भोक्ता सुगदो नैकदोग्रजः निर्विण्णः सदा महर्षि लोकादिष्टनमद्भुतः सनातनतमः कपिलः कपिरव्ययः स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः हरोद्रः कुण्डली चक्री विक्रम्योर्जितशासनः शब्दादिगशब्दसः शिशिरश्वरिवरीकरः अक्रूरः पेशलो दक्षो दक्षिणक्षमिणाम्बरः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः
उदारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपोऽनन्तश्रीर्षितमन्युरभयापहः चतुरस्रोगवीरात्मा विदिशो व्यादिशो दिशः अनादिर्भुर्भुवो लक्ष्मीसुवीरो रुचिराङ्गदः तननोदनजन्मादर भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पः सप्रजागरः ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवः प्रणः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्ममृत्युजरादिगः भूर्भुवः स्वस्तयुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृत्यज्ञकृत्यज्ञे यज्ञभुक्तिज्ञसाधनः यज्ञान्तकृत्यज्ञभुक्तिमन्मन्नादये च आत्मयो निःस्वयं जातो एकानः सामगायनः देवकी नन्दनः स्रष्टा श्रुतीशः पापनाशनः शङ्खभृन्नन्दकी चक्रीशाङ्गधन्वागदाधरः तथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुध ॐ नम इति वनमालीगधीशाङ्गी शङ्की चक्रीचनन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु वनमालीगधीशाङ्गी शङ्की चक्रीचनन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु श्रीवासुदेवोऽभिरक्षतु ॐ नम इति श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानने श्रीराम नाम वरानन ॐ नम इति अच्युतानन्तगोविन्दनामोच्चारणभेषज नश्यन्ति सकला रोगा सत्यं सत्यं वदाम्यहम् अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः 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 अच्युताय नमः अच्युताय नमः अनन्ताय नमः गोविन्दाय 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 नमः
अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः गुरुवारदेवारिनिकायकालं संसारसिन्धोरपरञ्चकूलम् कृष्णाप्रदत्ताक्षयसिन्धुकूलं भवार्णवस्योत्तरणानुकूलम् प्रमालनीलं धृतहेममालं विश्वस्य मूलं विविधोरुलीलम् भीष्मे विलोलं भुवने कपालं भक्तालवालं प्रणमामि बालम् उलूखलं धामवरेण बद्ध्वा कर्षन् भवान् भूमिरुहोऽन्यपातयत् निपत्यपाशे च कलिं खलं हरे विभिन्द्य विद्याद्वयमद्य सद्यः अपारे क्षीरोधे पृथुमथनसंसादितसुधा निर्नैवागृह्णातुरसुमथितां किन्तु सुगवाम् पयः पायं पायं रुचिरनवनीतं च समदन् प्रपेदेनोत्तृप्तिं बत भगवतः पश्यत कृपाम् नमामि कृष्णं प्रविलुप्ततृष्णं स्मरामि बालं मनसा सदालं भजामि देवं गुरितो गलावं दयाभिरामं दयितुं निकामम् पञ्चमे स्वीयपर्याय कृष्णसेवामहोत्सवे विश्वेशतीर्थयतिना रचितं पद्यपञ्चकम् तपस्वाध्याय शुश्रूषा कृष्णपूजारथं मुनिम् विश्वेशमिष्टदं वन्दे परुराट् चक्रवर्तिनम् श्रीकृष्णार्पणमस्तु।